श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ चतुर्दशोऽध्यायः। 14வது अध्यायं तिथियम्मयार् करुवुरुदल्। श्रीशुक उवाच निशम्य कौशारविनोपवर्णितां हरे कथां कारणसूकरात्मनः पुनः स पप्रच्छ तमुद्यताञ्जलिर्न चातितृप्तो विदुरो धृतव्रतः। विदुर उवाच तेनैव तु मुनिश्रेष्ठ हरिणा यज्ञमूर्तिना आदितैत्यो हिरण्याक्षो हत इत्यनुशुश्रुम तस्य चोद्धरतः क्षोणीं स्वदंष्ट्राग्रेण लीलया दैत्यराजस्य च ब्रह्मन् कस्माद्धेतोरभून्मृधः। मैत्रेय उवाच साधुवीरत्वया पृष्टम् अवतारकथां हरेः यत्त्वं पृच्छसि मर्त्यानां मृत्युपाशविषादनीं ययोत्थानपदः पुत्रो मुनिना गीतयार्भकः मृत्योः कृत्वैव मूर्ध्यङ्घ्रिम् आरुरोहकहरेः पदम् अथात्राभीतिहासोऽयं श्रुतो मे वर्णितः पुरा ब्रह्मणा देवदेवेन देवानाम् अनुपृच्छतां दितिर्दाक्षायणी क्षक्ताः मारीचं कश्यपं पतिम् अपत्यकामाचकमे सन्ध्यायां हृच्छयार्दिता इष्ट्वाग्निजिह्वं पयसा पुरुषं यजुषां पतिं निम्लोचत्यर्क आसीनम् अग्न्यगारे समाहितं दितिरुवाच एष मां त्वत्कृते विद्वन् काम आतशरासनः दुनोति दीनां विक्रम्य रम्भामिव मदङ्गजः तद्भवान् दह्यमानायां सपत्नीनां समृद्धिभिः प्रजावतीनां भद्रं ते मय्यायुङ्क्ताम् अनुग्रहं भर्तर्याप्तोरुमानानां लोकान् आविशते यशः पतेर्भवद्विधो यासां प्रजया ननुजायते पुरा पिता नो भगवान् दक्षो दुहितृवत्सलः कं वृणीत वरं वत्सा इत्यपृच्छत नः पृथक् स विदित्वा आत्मजानाम्नो भावं सन्दानभावनः त्रयोदशादधातासां यास्ते शीलमनुव्रताः अत मे कुरु कल्याण कामं कञ्जविलोचन आर्तोपसर्पणं भूमन् अमोघं हि महीयसी इति तां वीरमारीचः कृपणां बहुभाषिणीं प्रत्याहानुनयन् वाचा प्रवृद्धान् अङ्गकश्मलाम् एष देहं विधास्यामि प्रियं भीरु यदिच्छसि तस्याः कामं न कः कुर्यात् सिद्धिस्त्रैवर्गिकीयतः सर्वाश्रमानुपादाय स्वाश्रमेण कलत्रवान् व्यसनार्णवमत्येति जलया नैर्यथार्णवम् यामाहुरात्मनो ह्यर्धं श्रेयस्कामस्य मानिनी यस्यां स्वधुरमध्यस्य
पुमां शरति विज्वरः यामाश्रित्य इन्द्रियारादीन् दुर्जयानितराश्रमैः वयं जयेमहे लाभिर्दस्युन्दुर्गपतिर्यता न वयं प्रभवस्तां त्वाम् अनुकर्तुं गृहेश्वरी अप्यायुषा वा कात्स्न्येन ये चान्ये गुणकृद्नवः अतापि काममेतं ते प्रजात्यैकरवाण्यलं यथा मां नाति ओचन्ति मुहूर्तं प्रतिपालय एषा घोरतमा वेला घोराणां घोरदर्शना चरन्ति यस्यां भूतानि भूतेशानुचराणिह एतस्यां साध्विसन्ध्यायां भगवान् भूतभावनः परीतो भूतपर्षद्भिः वृषेणाटति भूतराट् श्मशानचक्रानिलधूलिधूम्र विकीर्णविद्योतजटाकलापः भस्मावगुण्ठाम् अलरुक्मदेहो देवस्त्रिभिः पश्यति देवरस्ते न यस्य लोके स्वजनः परो वा नात्यादृतो नोत कश्चिद्विगर्ह्यः वयं व्रतैर्यच्चरणा भविद्धां माशास्महे जाम्बदभुक्तभोगां यस्यानवद्याचरितं मनीषिणो गृह्णन्त्यविद्यापटलं बिभित्सवः निरस्तसाम्यातिशयोऽपि यत्स्वयं पिशाचचर्यामचरद्गतिः सतां हसन्ति यस्याचरितं हि दुर्भगाः स्वात्मन् रतस्या विदुषः समीहितं यैर्वस्त्रमाल्याभरणानुलेपनैः स्वभोजनं स्वात्मतयोपलालितं ब्रह्मादयो यत्कृतसेतुपाला यत्कारणं विश्वमिदं च माया आज्ञाकरी तस्य पिशाचचर्या अहो विभुम्नश्चरितं विडम्बनं मैत्रेय उवाच सैवं संविदिते भर्त्रा मन्मथोन्मथितेन्द्रिया जग्राहवासो ब्रह्मर्षेर्विशलीव गतत्रपा स विदित्वाथ भार्यायास्तं निर्बन्धं विकर्मणि नत्वादिष्टाय रहसि तयातोपविवेशः अतोपस्पृश्य सलिलं प्राणानायं यवाग्यतः ध्यायन् जजापविरजं ब्रह्मज्योतिः सनातनम् दितिस्तु व्रीडिता तेन कर्मावद्येन भारत उपसंगम्य विप्रर्षिम् अधोमुख्यभ्यभाषत दितिरुवाच मामे गर्भमिमं ब्रह्मन् भूतानां वृषभो वदीत् रुद्रः पतिर्हि भूतानां यस्याकरवमंहसं नमो रुद्राय महते देवायोग्राय मीडुषे शिवाय न्यस्तदण्डाय धृतदण्डाय मन्यवे स न प्रसीदतां भामो भगवानुर्वनुग्रहः व्याधस्याप्यनुकम्प्यानां स्त्रीणां देवः सतीपतिः मैत्रेय उवाच स्वसर्गस्याशिषं लोक्यामाशासानां प्रवेपतिं निवृत्तसन्ध्या नियमो भार्यामाह प्रजापतिः कश्यप उवाच अप्रायत्यात् आत्मनस्ते दोषान्मौहूर्ति हादुतः मन्निदेशादिचारेण देवानां चातिहेलनात्
भविष्यतस्तौ अभद्रौ अभद्रे जाठराधमौ लोकान् सपालान् स्त्रींश्चण्डी मुहुराग्रन्थयिष्यतः प्राणिनां हन्यमानानां दीनानाम् अकृतागसां स्त्रीणां निगृह्यमानानां कोपितेषु महात्मसु तदा विश्वेश्वरः क्रुद्धो भगवान् लोकभावनः अनिष्यत्यवतीर्यासौ यथाद्रिंशतपर्वदृक् इतिरुवाच पदं भगवता साक्षात् सुनाभोतारबाहुना आशासे पुत्रयोर्मह्यं मा क्रुद्धाद् ब्राह्मणाद्विभो न ब्रह्मदण्डदत्तस्य न भूतभयतस्य च नारकाश्चानुगृह्णन्ति यां यां योनिमसौ गतः कश्यप उवाच कृतशोकानुतापेन सद्यः प्रत्यवमर्शनात् भगवत्युरुमाना च भवे मय्यपि चादरात् पुत्रस्यैव तु पुत्राणां भवितैकसतां मतः गास्यन्ति यद्यशच्छुद्धं भगवत्यशसा समम् योगैर्हेमेव दुर्वर्णं भावयिष्यन्ति साधवः निर्वैरादिभिरात्मानं यच्छीलमनुवर्तितुम् यत्प्रसादादितं विश्वं प्रसीदति यदात्मकं सस्वदृग्भगवान् यस्य तोष्यते अनन्ययादृशा स वै महाभागवतो महात्मा महानुभावो महतां महिष्ठः प्रवृद्धभक्त्या ह्यनुभाविताशये निवेश्य वैकुण्ठमिमं विहास्यति अलं पटशीलधरो गुणाकरो हृष्टः परध्या व्यतितो दुःखितेषु अभूतशत्रुः जगतः शोकहर्ता नैदागिकं तापमिवोढुराजः अन्तर्बहिश्चामलमब्जनेत्रं स्वपूरुषेच्छानुगृहीतरूपं पौत्रस्तव श्रीललनाललामं द्रष्टा स्फुरत्कुण्डलमण्डिताननं मैत्रेय उवाच श्रुत्वा भागवतं पौत्रम् अमोदत दिदिर्भृशं पुत्रयोश्च वदं कृष्णाद्विदित्वासीन्महामनाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दितिकश्यपसंवादे चतुर्दशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।